विषये अनेके नियमाः इदं सर्वम् अस्माभिः प्राचीनेषु न्यायग्रन्थेषु द्रष्टुं शक्यते इति सूचयामि। तत्र अन्यदपि उच्यते। अस्माकं दर्शनद्वयमस्ति, एकं वैशेषिकदर्शनम् अनन्तरं न्यायदर्शनम् इति। तत्र वैशेषिकदर्शने सप्तपदार्थाः निरूप्यन्ते इति कैश्चित् श्रुतं स्यात्। गौतमदर्शने न्यायदर्शने षोडशपदार्थाः वर्तन्ते। तत्र किमर्थम् एते षोडशपदार्थाः तेन गौतमेन निरूप्यन्ते इत्युक्ते वस्तुगत्या अस्माभिः ज्ञातव्यं गौतमेन षोडशपदार्थाः इति के निरूप्यन्ते? प्रमाण प्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्त अवयव तर्क वाद जल्प वितंडा हेत्वाभास छल जाति निग्रह स्थान इत्येवं रीत्या षोडशपदार्थाः। एतेषां षोडशपदार्थानां तत्त्वज्ञानेन मोक्षो भवति इति गौतमः वदति। अत्र अस्माभिः इदम् अवगन्तव्यं गौतमेन प्रदर्शिताः इमे षोडशपदार्थाः के भवन्ति इत्युक्ते वादविवादार्थम् उपयुक्ताः एव पदार्थाः गौतमेन निरूपिताः। द्वयोर्मध्ये तत्त्वनिश्चयाय यदि कश्चन संवादः कर्तव्यः तर्हि कथं कर्तव्यं, किं किं तदर्थं ज्ञातव्यम् इति इदमेव गौतमेन पाठितमस्ति। तदेव न्यायदर्शनम्।